सोममस्विना सरस्वतीना शुभगामयस्करत तन्नो वातो मयो भुवातु भेखजन् तन्माता पृथिवी तत्पिता द्यौः तद्रावणः सोमसुतो मयो भुवस्तदस्विना शृणुतं विष्णाजुवम् जगतसुखस्पतिं धियं दिन्वमवसेहुमहे वयं भूभानो यथा सत्प्रधेरक्षिता पायुरकब्दः स्वस्ति न इन्द्रो वृतस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः वृष्णिमातरः शुभं जावानो विदधे कुजन्मयः अग्निजुह्वामनवः सूरकक्षसो विश्वेनो देव गमन्यः भद्रं कर्णेभिः शृणुयाम देव भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुवाग्मुसस्तनोभिर्व्यसेमहि देवहितं जलायुः शतमिन्नु शरदो अन्तिदेवा जत्रा नक्षत्राजरसन्तनो नाम पुत्रासो चत्र पितरो भवन्ति भानो मध्यारीरिपतायुर्गन्तोः अदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितं तं पत्नीभिरनुवत्सेम देवाः पुत्रैर्भ्रातैर्विरुतवा हिरण्यैः नाकं गृभ्राणाः सुकृतस्य लोके तृतीये प्रशे अधिरोचने विवः द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञं शान्तिः शान्तिरेव शान्तिः सामं शान्तिरेति ॐ यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।